वंदे वाणी विनायकौ नमः सर्वेभ्यः संस्कृतानुरागिभ्यः भवतां सर्वेषां हार्दं हार्दं स्वागतं। मित्राणि, अधुना वयं एसएसबी पाठ्यक्रमस्य द्वितीयविभागे हिस्ट्री ऑफ संस्कृत लिटरेचर इति विभागे एकः अंशः वर्तते पवनदूतम् इति। तर्हि पवनदूतं पूर्वं कैश्चिदपि न पठितं स्यात्, यतोहि उत्कलस्य विश्वविद्यालयेषु अयं ग्रन्थः न अन्तर्भवति। तथापि परीक्षादृष्ट्या अस्माभिः ज्ञातव्यमेव, कदाचित् एसएसबी परीक्षायां प्रश्नः आगच्छेत्, अतः तदेव काव्यम् अधिकृत्य केचन परीक्षा उपयोगिनः अंशाः अधुना समालोच्यन्ते। भवतां सर्वेषां हार्दं हार्दं स्वागतं। भवन्तः यदि एसएसबी पाठ्यक्रमस्य सिद्धतां कुर्वन्ति परीक्षायै, तर्हि भवन्तः अन्तं पर्यन्तं पश्यन्तु, तेन भवतां लाभः भविष्यति, नैके अंशाः भवद्भिः ज्ञास्यन्ते। अस्तु, तर्हि आरभामहे। यदि एतावत् पर्यन्तं भवन्तः सब्स्क्रैब् न कृतवन्तः तर्हि इदानीं सब्स्क्रैब् कुर्वन्तु। अहं पूर्वं न उक्तवान्, परन्तु इदानीं परीक्षायां बहवः छात्राः इच्छन्ति सिद्धतां कर्तुं। यदि भवन्तः सब्स्क्रैब् न कुर्वन्ति तर्हि भवतः कृते नोटिफिकेशन् न गच्छति। अतः यदि इच्छन्ति भवन्तः एतादृशं परीक्षा उपयोगिनम् अंशं प्राप्तुं, तर्हि इदानीं सब्स्क्रैब् कुर्वन्तु। पुनः अन्तं पर्यन्तं ससावधानं भवन्तः पश्यन्तु। तर्हि पश्यतु, आदौ पवनदूतस्य कविपरिचयः प्राप्यते। तर्हि पवनदूतस्य कविः यः वर्तते सः श्रीधोयिकः इति वर्तते। सः अन्तिमे लिखति श्रीधोयिकः इति श्लोकस्य सन्दर्भे तत्र आगच्छति, स्वस्य नाम अपि उल्लिखितं वर्तते। तर्हि कुत्रचित् धोयि इति एव वर्तते, धोयि एव। पुनः तस्य उपाधिः वर्तते कविराज इति उपाधिः। तस्य जन्मस्थानं वङ्गप्रदेशः। यदि परीक्षायाम् आगच्छति धोयि कविः कुत्रत्यः, तर्हि वङ्गीयः वर्तते, वङ्गप्रदेशः वर्तते। जन्मस्थानं वङ्गप्रदेशः अस्ति। पुनः तस्य गोत्रं काश्यपगोत्रम् अस्ति। अत्र मतैक्यं नास्ति चेदपि काश्यपगोत्रम् इति बहुषु पाण्डुलिपिषु दर्शनं प्राप्यते। तस्य जातिः ब्राह्मणजातिः, काश्यपगोत्रीयः ब्राह्मणजातिः वर्तते, नाम वर्णः ब्राह्मणः वर्तते। तस्य वृत्तिः आसीत् लक्ष्मणसेनस्य, नाम गौडनराधिपः यः आसीत् तस्य लक्ष्मणसेनस्य सभापण्डितः, सभारत्नः एषः आसीत्। तर्हि यदि प्रश्नः आगच्छति धोयि कविः कस्य सभापण्डितः आसीत्, लक्ष्मणसेनः यः आसीत् राजा, तस्य लक्ष्मणसेनस्य सभापण्डितः आसीत्। वक्तुमिच्छामि, लक्ष्मणसेनस्य सभायां, राजसभायाम् इतोपि नैके पण्डिताः आसन्। यथा अत्र अस्ति, पश्यतु, गोवर्धन च, अत्र गोवर्धनं च इति भवति। प्रथमे लिखितमस्ति गोवर्धनं च शरणो जयदेवो उमापतिः कविराजश्च रत्नानि समितौ लक्ष्मणस्य च इति। तर्हि गोवर्धनः, शरणः, जयदेवः, उमापतिः, कविराजः इति लक्ष्मणसेनस्य रत्नानि आसन्। अत्र कविराजः अपि धोयि इत्यस्य उपाधिः वर्तते। अस्माभिः पञ्चरत्न, यथा विक्रमादित्यस्य राजसभायां प्रायः नवरत्नानि आसन्, अत्र पञ्चरत्नानि आसन्। पञ्चरत्नानि, रत्नानि समितौ, लक्ष्मणस्य समितौ, लक्ष्मणस्य नाम लक्ष्मणसेनस्य। तर्हि तस्य राजसभायां, लक्ष्मणसेनस्य राजसभायाम् अयं कविराजः धोयि इति आसीत्। धोयिकः इति तस्य नाम अपि वर्तते। तदनन्तरं पश्यामः पवनदूतस्य परिचयः। अत्र पवनदूतस्य परिचयसन्दर्भे अस्य रचनाकालः यदि दृश्यते तर्हि रचनाकालः भवति द्वादशशताब्देः उत्तरार्धमेव। धोयि कविः द्वादशशताब्दौ आसीत्, तर्हि द्वादशशताब्देः उत्तरार्धं भवति अस्य रचनाकालः। पुनः अस्य काव्यविधा यदि पश्यामः, एतत् दूतकाव्यं भवति, खण्डकाव्यं भवति, गीतिकाव्यम् अपि भवितुमर्हति, गीतिकाव्यम् इति अपि भवति। तर्हि यदि प्रश्नः आगच्छति एतत् कीदृशं दूतकाव्यं, यतोहि दूतत्वेन पवनदूतम् इति नाम्ना एव ज्ञायते। पुनः सर्गबन्धः नास्ति, एतत् मेघदूतवत् भवति, तर्हि खण्डकाव्यं भवति। पुनः गीतिकाव्यम् अपि वर्तते।
अस्य पवनदूतस्य श्लोकसङ्ख्या का? इम्पोर्टेण्ट् क्वश्चिन्, बहुत्र परीक्षासु प्रश्नः समायास्यति, नाम सम्भवः वर्तते। नाम अस्य ग्रन्थस्य श्लोकसङ्ख्या का, कति श्लोकाः वर्तन्ते? भवन्तः यदि ग्रन्थं पश्यन्ति तर्हि ज्ञातुं शक्नुवन्ति, तत्र 1,100 101 श्लोकाः सन्ति। अन्तिमे पुनः श्लोकत्रयेषु अथवा श्लोकचतुष्टयेषु स्वस्य परिचयं ददाति ग्रन्थकर्ता स्वस्य। परन्तु मेघदूतस्य कति श्लोकाः वर्तन्ते इति 101 वर्सेस् इन् पवनदूतस्य एव, क्षम्यतां, पवनदूतस्य कति श्लोकाः भवन्ति इति प्रश्नः आगच्छति चेत् 1,100 भवति। पुनः अस्य ग्रन्थस्य यत् छन्दः वर्तते, किं छन्दः, केन छन्दसा श्लोकाः रचिताः? अत्र मन्दाक्रान्तछन्दः वर्तते। मन्दाक्रान्तछन्दसः लक्षणमपि भवन्तः जानीयुः। मन्दाक्रान्ताम्बुधिरसनगैर्मोहनौ तौ गयुग्मम् इति। तर्हि मन्दाक्रान्तछन्दसा श्लोकाः रचिताः सन्ति धोयिकविना पवनदूत इति खण्डकाव्ये अथवा दूतकाव्ये। अस्य काव्यस्य रीतिः वर्तते वैदर्भीरीतिः। पुनः अस्य प्रश्नः आगच्छति, रीतिः का, छन्दः किं, श्लोकसङ्ख्या कति, अङ्गीरसः कः? अस्य ग्रन्थस्य अङ्गीरसः कः वर्तते? मुख्यः रसः, प्रधानः रसः कः? शृङ्गारः वर्तते, परन्तु अत्र विप्रलम्भशृङ्गारः वर्तते। तर्हि विप्रलम्भशृङ्गारः मेघदूते अपि अस्ति, अत्रापि वर्तते। उपजीव्य काव्यं किमस्ति? एतत् प्रमुखं भवति। नाम किं काव्यम् अधिकृत्य, किं काव्यम् आदाय, किं काव्यम् अनुसृत्य धोयिकविना पवनदूतकाव्यं रचितं। तर्हि अत्र उपजीव्यकाव्यं भवति मेघदूतम्। अतः मेघदूते यथा कथा वर्तते तथा कथायामपि साम्यता दृश्यते। पुनः तथा छन्दसः संयोजना, पुनः तत्र चित्रणं, भौगोलिकचित्रणम्, एतत् सर्वं, मार्गसन्देशः, पुनः दूतकल्पनम्, एतत् सर्वमपि पवनदूतकाव्ये दृश्यते। नाम मेघदूतस्य प्रभावः अत्र दरीदृश्यते। तर्हि अस्माभिः एते अंशाः ज्ञाताः, प्रमुखः अंशः भवन्तः एतत् किञ्चित् काव्यविधा, श्लोकसङ्ख्या, छन्दः, रीतिः, रीतिः, अङ्गीरसः, उपजीव्यकाव्यम् इति एतत् किञ्चित् भवन्तः स्मरन्तु। तदनन्तरमस्ति अस्य काव्यस्य नायकः कः? तर्हि नायकः अस्ति गौडनरेशः लक्ष्मणसेनः, परमेश्वर परमभट्टारक परमवैष्णव महाराजाधिराजः कविराजः अपि लक्ष्मणसेनः वर्तते, उपाधिः आसीत्। तर्हि यथा राज्ञः कृते उपाधिः दीयते स्म, तर्हि तस्य कृते एतत् उपाधित्वेन प्रदत्तम् अस्ति। तर्हि परमेश्वर परमभट्टारक परमवैष्णव महाराजाधिराजः कविराजः इति उपाधिना विभूषितः अयं लक्ष्मणसेनः, यः गौडाधिपः आसीत्, गौडनरेशः, गौडदेशे राजा आसीत्। पुनः अस्य काव्यस्य नायिका या अस्ति सा तु कुवलयवती नायिका। कुवलयवती गन्धर्वकन्या वर्तते, जनैक गन्धर्वकन्या वर्तते कुवलयवती। तर्हि तस्याः निवासः कुत्र? न चन्दनाद्रौ। चन्दनाद्रिः नाम किं? मलयपर्वतः। तर्हि मलयपर्वतस्य अपरं नाम किम् इति प्रश्नः आगच्छति। चन्दनाद्रिः नाम चन्दनवृक्षाः तत्र बहवः आसन्। अतः मलयपर्वते कनकनगरी इति सुन्दरी नगरी आसीत्। तस्यां नगर्याम् अस्याः कुवलयवत्याः निवासः आसीत्। एषा कुवलयवती नायिका वर्तते। पुनः नायकः अस्ति लक्ष्मणसेनः। परन्तु अत्र भेदः कः चेत् अत्र दूतः पवनः अस्ति, मेघः नास्ति। परन्तु यथा मेघदूते यक्षः प्रेषयति यक्षिण्याः कृते दूतं, परन्तु अत्र किञ्चित् वैपरीत्यं दृश्यते। अत्र नायिका कुवलयवती कामाशक्ता सती, विरहवेदनायां पीडिता सती, पत्युः वियोगेन नाम प्रेमिकस्य वियोगेन सन्तप्ता वर्तते। तर्हि लक्ष्मणसेनस्य अत्र मुख्यविषयः द्रष्टुं शक्यते। पश्यतु, गौडनरेशः लक्ष्मणसेनस्य प्रेमपासेन बद्धा कुवलयवती नाम्नी गन्धर्वकन्या पवनं दूतरूपेण प्रेषयति, सन्देशं प्रदाय दूतरूपेण प्रेषयति। तर्हि दूतः मलयपर्वतस्य मरुतः वर्तते, पवनः वर्तते। सः नायकस्य कृते नाम गौडनरेशलक्ष्मणसेनस्य कृते सन्देशं नयति। तर्हि अत्र सन्देशं प्रेषयति का? नायिका गन्धर्वकन्या कुवलयवती प्रेषयति। तर्हि कुवलयवती इदानीं
विरहवेदनायाम् अस्ति, पत्युः वियोगेन प्रेमिकस्य वियोगेन सन्तप्ता वर्तते। यदा लक्ष्मणसेनः दाक्षिणात्यराज्यं विजित्य आगच्छन् आसीत् तस्मिन् समये मलयपर्वते गन्धर्वकन्या एषा कुवलयवती तस्य प्रेमणि बद्धा, पुनः तस्य स्नेहेन बद्धा, अतः इदानीं तेन मेलितुम् इच्छति एषा कुवलयवती। अतः कामासक्ता सती सा इदानीं पवनम् अपि दूतरूपेण प्रेषयति। तत्र अस्मिन् ग्रन्थे अस्माभिः द्रष्टुं शक्यते लक्ष्मणसेन कृतं दाक्षिणात्यविजयमपि ग्रन्थं नाम काव्यमिदं सूचयति। अस्मिन् काव्ये द्रष्टुं शक्यते यत् सम्पूर्णमपि दाक्षिणात्यराज्यं विजित्य यदा सः प्रत्यावर्तनं करोति स्म लक्ष्मणसेनः, तस्मिन् समये मलयपर्वते अथवा चन्दनाद्रौ तस्य लक्ष्मणसेनस्य रूपसौन्दर्यं दृष्ट्वा पराक्रमं दृष्ट्वा एषा कुवलयवती प्रेमपाशेन बद्धा, तस्य प्रेमपाशेन एषा बद्धा। अतः इदानीं लक्ष्मणसेनः गौडदेशं गतवान्, परन्तु तस्मिन् लक्ष्मणसेने इदानीं कुवलयवती श्निह्यति, प्रीणाति। तर्हि तस्याः कुवलयवत्याः मनः इदानीं चञ्चलं वर्तते, पतिना सह प्रेमिकेण सह मेलितुम् उद्युक्ता, पुनः कामासक्ता सती इदानीं पवनं दूतरूपेण प्रेषयति। कथासाम्यं वर्तते मेघदूतस्य, परन्तु अत्र भेदः किञ्चित् भवद्भिः द्रष्टव्यम्। अत्र नायिका एव दूतं प्रेषयति पवनं मलयपर्वततः गौडदेशपर्यन्तं, तत्र मार्गवर्णनामपि करोति मध्ये मध्ये के आगच्छन्ति इति। तत्र दूतस्य यदि गमनस्थलम् अस्माभिः दृश्यते तर्हि दूतस्य गमनारम्भस्थानं किमस्ति? मलयपर्वतः वर्तते, चन्दनाद्रिः वर्तते। यतोहि मलयपर्वते इदानीं कुवलयवती अस्ति, तर्हि कुवलयवती प्रार्थयति पवनं, हे भवन्तः इदानीं गौडदेशं गच्छन्तु, भवतः पुत्रः सीतायाः सन्देशम् आनीय रामाय दत्तवान्, तर्हि तथापि यदि भवतः पुत्रः तथा कर्तुं शक्नोति तर्हि भवन्तः अपि कर्तुं शक्नुवन्ति। तर्हि पवनपुत्रः हनुमान् अपि सीतायाः समीपं गतवान्, अत्र रामायणस्य कथा अपि उद्धृता वर्तते। तद्द्रष्टुं भवद्भिः शक्यते यदि भवन्तः मूलग्रन्थं किञ्चित् अवलोकयन्ति। तर्हि दूतस्य गमनारम्भस्थानं वर्तते मलयपर्वतः, गन्तव्यस्थानं कुत्र पर्यन्तं सः गच्छति? गौडप्रदेशस्य राजधानी विजयपुरपर्यन्तं। तर्हि अन्तिमस्थलं कुत्र अस्ति? गौडदेशस्य राजधानी। तर्हि गौडप्रदेशस्य राजधानी का? विजयपुरं वर्तते। तर्हि मलयपर्वततः विजयपुरपर्यन्तं सः गच्छति पवनः। तर्हि सा नायिका कुवलयवती मार्गं निर्दिशति, इतः इतः गन्तव्यं, कथं गन्तव्यं, मध्ये नदी आगच्छति, नद्यां तत्र रमणीयः अपि स्नानं कुर्वन्ति। तस्मिन् समये पुनः मन्दिरेषु घण्टानादः भवति, एतत् सर्वं पूजार्चना भवति। यथा मेघदूते वर्णना भवति तथैव अत्रापि वर्णना वर्तते। तत्र दूतस्य गमनवेलायां कः ऋतुः भवति? वसन्तऋतुः यदा आगच्छति तत्र किं भवति? आषाढस्य प्रथमदिवसे मेघमाश्लिष्टसानुमिति मेघदूते आषाढस्य प्रथमदिवसे एव मेघं दृष्ट्वा सः दूतरूपेण प्रेषयति प्रेमिकायाः वियोगेन सन्तप्तः यक्षः। परन्तु अत्र किं भवति? वसन्तऋतुः अस्ति। तर्हि वसन्तऋतुः समये यदा वसन्तऋतुः आरभ्यते तस्मिन् समये एव एषा कुवलयवती कामासक्ता इदानीं दूतं प्रेषयति। कुत्र? विजयपुरं प्रति, गौडदेशं प्रति। मध्ये पाण्डादेशः आगच्छति, ययातिनगरी आगच्छति, नगर्यः बहवः आगच्छति, काञ्चीपुरम् आगच्छति, तत्र वर्णनं वर्तते। पुनः दूतस्य मार्गे नद्यः, अत्र पञ्चनद्यः वर्णिताः वर्तन्ते। मध्ये गङ्गा, गोदावरी, कावेरी, शुवला, ताम्रपर्णी इति नद्यः समागच्छन्ति दूतस्य मार्गे। यदा नाम पवनः गच्छति मलयपर्वततः कुत्र? गौडप्रदेशं नाम राजधानीं प्रति, गौडप्रदेशस्य राजधानीं प्रति, विजयपुरं प्रति। तस्मिन् समये तस्य मार्गे एताः नद्यः समागच्छन्ति। तर्हि मध्ये मध्ये नदीनामपि प्रशंसा कृता वर्तते। नदीनां जलं कीदृशं भवति, नद्यां काः स्नानं कुर्वन्ति, पुनः तासाम् इच्छा कीदृशी भवति, तासां सन्तप्तस्य दूरीकरणं कथं भविष्यति, एतत् सर्वमपि वर्णना कृता वर्तते। पुनः प्रसिद्धा सूक्तिः एका वर्तते, यथा तत्र आसीत् याचामोघा वरमधिगुणे नाधमे लब्धकामा मेघदूते, अत्रापि तथैव वर्तते। प्रायो भिक्षा भवति विफला नैव युष्मद्विधेषु। हे पवन, भवन्तः किञ्चित् गच्छन्तु,
भवतां कृते यदि कश्चन प्रार्थनां करोति, भिक्षां याचते, तर्हि कदापि विफला न भवति। अतः उच्यते प्रायो भिक्षा भवति विफला नैव युष्मद्विधेषु। प्रायः चतुर्थे अथवा पञ्चमश्लोके अन्तिमपङ्क्तौ अन्तिमा पङ्क्तिः वर्तते, एषा प्रसिद्धा सूक्तिः अस्ति। अत्र कस्य कृते उक्तिः वर्तते? पवनस्य कृते। कस्याः उक्तिः इयम्? एषा उक्तिः कुवलयवत्याः वर्तते। कुवलयवती वदति, अहं प्रार्थयामि भवन्तः किञ्चित् मत्सकाशात् सन्देशं नीत्वा मम प्रेमिकस्य समीपं गच्छतु, राज्ञः समीपं गच्छतु, लक्ष्मणसेनस्य समीपं गच्छतु, यः गौडाधीपः वर्तते। तर्हि इदानीं पवनः गच्छति, पुनः तत्र गत्वा वदति राज्ञः समीपे एतादृशी स्थितिः वर्तते, या इदानीं चञ्चला प्रतीयते, भवतां चित्रमेव मनसि निधाय सर्वदा तिष्ठति, पुनः भोजनादिकं न करोति, पुनः नाम कामज्वलया पीडिता वर्तते इदानीं, नाम अधिका कामशक्ता अस्ति। तर्हि एतत् किञ्चित् वियोगः दर्शयति, वियोगः दृश्यते अत्र। यद्यपि अत्र शृङ्गारः अस्ति, परन्तु एषः शृङ्गारः सम्भोगशृङ्गारः नास्ति, विप्रलम्भः वर्तते। यत्र नायिकानायकयोः मेलनं भवति तत्र सम्भोगशृङ्गारः भवति। तर्हि अत्र यतोहि नायिकानायिकयोः वियोगः अस्ति, अतः विप्रलम्भशृङ्गारः वर्तते इति। एतत् अंशाः परीक्षायाः कृते उपयोगिनः स्युः इति मे मतिः। भवतां कृते अयं प्रयासः आसीत्। यदि भवन्तः चिन्तयन्ति एषः प्रयासः अन्येषां कृते अपि उपकाराय स्यात्, तर्हि भवन्तः किञ्चित् अन्येषां कृते प्रेषयन्तु, येन सर्वेपि SSB परीक्षायाः कृते ये सिद्धतां कुर्वन्ति, सर्वेपि छात्राः, सर्वेपि विद्यार्थिनः उपयोगिनः भविष्यन्ति, नाम सर्वेपि अत्र उपकृताः भवेयुः इति अहम् आशासे। भवतां सर्वेषां कृते पुनः पुनः शुभकामनाः वितीर्यन्ते। अस्तु मित्राणि, वयं पुनर्मिलामः आगामिन्यां कक्षायाम् इतोपि नूतनान् अंशान् अधिकृत्य वयम् अग्रे सरामः। एतत् अन्येषां कृते प्रेषयन्तु इति निवेद्य विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतम्।